ब्रह्मकृत श्री नृसिंहस्तोत्रम्। ब्रह्मोवाच भवानक्षरमव्यक्तमचिन्त्यं गुह्यमुत्तमं कूटस्थमकृतं कर्तृसनातनमनामयं साङ्ख्यायोगे च या बुद्धिस्तत्त्वार्थपरिनिष्ठिता तां भवान् वेदविद्यात्मा पुरुषः शाश्वतो ध्रुवः। त्वं व्यक्तश्च तथा व्यक्तस्तत्त्वः सर्वमिदं जगत् भवान्मया वयं देव भवानात्मा भवान् प्रभुः चतुर्विर्भक्तमूर्तिस्त्वं सर्वलोकविभुर्गुरुः चतुर्युगसहस्रेण सर्वलोकान्तकान्तकः प्रतिष्ठा सर्वभूतानामनन्तबलपौरुषः कपिलप्रभृतीनां च यतीनां परमागतिः अनादिमध्यनिधनः सर्वात्मा पुरुषोत्तमः षष्ठा त्वं च संहर्ता त्वमेकुलो लोकभावनः भवान् ब्रह्म च रुद्रश्च महेन्द्रो वरुणो यमः भवान् कर्ता विकर्ता च लोकानां प्रभुरव्ययः पराञ्च सिद्धिं परमं च देवं परञ्च मन्त्रं परमं मनश्च परञ्च धर्मं परमं यशश्च त्वामाहुरग्र्यं पुरुषं पुराणं परञ्च सत्यं परमं हविश्च परं पवित्रं परमञ्च मार्गं परञ्च होत्रं परमञ्च यज्ञं त्वामाहुरग्र्यं पुरुषं पुराणं परं शरीरं परमञ्च धाम परञ्च योगं परमाञ्च वाणीं परं रहस्यं परमां गतिञ्च त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परञ्च यत्परं परं परस्यापि परञ्च देवं परं परस्यापि परं प्रभुञ्च त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं प्रधानं परं परस्यापि परञ्च तत्त्वं परं परस्यापि परञ्च धाता त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं रहस्यं परं परस्यापि परं परं यत् परं परस्यापि परं तपो यत् त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं परायणं परञ्च गुह्यञ्च परं च धाम परञ्च योगं परमं प्रभुत्वं त्वामाहुरग्र्यं पुरुषं पुराणम् इति श्रीहरिवंशे भविष्यपर्वणि 47 ब्रह्मकृत श्री नरसिंहस्तोत्रम्।